नमो नमः। एकादशकक्ष्यायाः ऋतिका प्रथमः भागः इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं ऋतिका इति एकादशकक्ष्यायाः तृतीयपाठस्य द्वितीयं भागं पठामः। पाठस्य नाम अस्ति शीलम् एतत् प्रशस्यते इति। मित्राणि, प्रथमे भागे सम्बन्धिभिः सह सम्यक् व्यवहारः करणीयः। चक्षुषा, मनसा, वाचा, कर्मणा च सम्यक् चिन्तनीयम्। इच्छाः वशीकृत्य कार्यं करणीयम्। अस्थिरमनसां जनानाम् उपकारः अपि कष्टदायकः भवति इत्येषु विषयेषु कानिचित् सुन्दराणि हितकराणि सुभाषितानि पठितवन्तः। पुनः अस्मिन् भागे कानिचित् सुन्दराणि सुभाषितानि पठिष्यामः। अग्रिमः श्लोकः अस्ति यथा भूमिः तथा तोयं, यथा बीजं तथाङ्कुरः, यथा देशः तथा भाषा, यथा राजा तथा प्रजा। वैद्यकीय सुभाषितम् इति ग्रन्थात् गृहीतः अयं श्लोकः। अस्य पदच्छेदः अस्ति यथा भूमिः तथा तोयं, यथा बीजं तथा अंकुरः, यथा देशः तथा भाषा, यथा राजा तथा प्रजा। अन्वयं पश्यामः। यथा भूमिः तथा तोयं, यथा बीजं तथा अंकुरः, यथा देशः तथा भाषा, यथा राजा तथा प्रजा। अधुना शब्दार्थान् पश्यामः। यथा इति अव्ययपदम् अस्ति, अर्थात् येन प्रकारेण इति भावः। भूमिः इत्यत्र भूमि इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् पृथ्वी। तथा इति अव्ययपदम् अस्ति, अर्थात् तेन प्रकारेण इति भावः। तोयम् इत्यत्र तोय इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् जलम्। बीजम् इत्यत्र बीज इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् मूलम्। अंकुरः इत्यत्र अंकुर इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् स्फुटितः अथवा सस्यम् इति। देशः इत्यत्र देश इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् स्थानम्। भाषा इति पदं भाषा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तौ एकवचने च अस्ति। राजा इत्यत्र राजन् इति नकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् नृपः। प्रजा इत्यत्र प्रजा इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् सन्ततिः अथवा राज्यनिवासिनः। इदम् अवधेयम् अस्ति। यथा तथा इति अव्यययोः प्रयोगः सह एव भवति। उदाहरणानि सन्ति। यथा भूमिः तथा तोयं, यथा गुरवे रोचते शिष्यः तथा करोति, यथा देशः तथा भाषा, यथा राजा तथा प्रजा। भावार्थः अस्ति यादृशी भूमिः भवति, जलस्य आस्वादः अपि तादृशः एव भवति। यथा बीजं भवति, तस्य अंकुरः अपि तथैव भवति। यथा देशः भवति, तथैव भाषा अपि भवति। यस्य देशस्य राजा यथा व्यवहरति, तथैव प्रजा अपि व्यवहरन्ति। अतएव अस्माकं व्यवहारः सम्यक् भवेत्, तदा समाजस्य निर्माणम् अपि सम्यक् भविष्यति। सम्प्रति प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। तथा इति अव्ययस्य प्रयोगः केन सह भवति?
तथा इति अव्ययस्य प्रयोगः यथा इति अव्ययेन सह भवति। यथा इत्यनेन कः आशयः अस्ति? यथा इत्यनेन आशयः येन प्रकारेण इति अस्ति। तथा इति अव्ययेन कः भावः अस्ति? तथा इति अव्ययेन भावः तेन प्रकारेण इति अस्ति। येन प्रकारेण भूमिः भवति तेन प्रकारेण किं भवति? येन प्रकारेण भूमिः भवति तेन प्रकारेण जलं भवति। येन प्रकारेण बीजं भवति तेन प्रकारेण किं भवति? येन प्रकारेण बीजं भवति तेन प्रकारेण अंकुरः अर्थात् सस्यं भवति। किं येन प्रकारेण देशः अस्ति तेन प्रकारेण भाषा अपि अस्ति। आम्, येन प्रकारेण देशः अस्ति तेन प्रकारेण भाषा अपि अस्ति। येन प्रकारेण नृपः व्यवहरति तेन प्रकारेण के व्यवहरन्ति। येन प्रकारेण नृपः व्यवहरति तेन प्रकारेण राज्यनिवासिनः अपि व्यवहरन्ति। अग्रिमः श्लोकः अस्ति कराविव शरीरस्य नेत्रयोरिव पक्ष्मणि अविचार्य प्रियं कुर्यात् तन्मित्रं मित्रमुच्यते। सुभाषितरत्न भाण्डागारम् इति ग्रन्थात् गृहीतः अयं श्लोकः। अस्य श्लोकस्य पदच्छेदः अस्ति करौ इव शरीरस्य नेत्रयोः इव पक्ष्मणि अविचार्य प्रियं कुर्यात् तत् मित्रं मित्रम् उच्यते। अन्वयः करौ शरीरस्य इव पक्ष्मणि नेत्रयोः इव यत् मित्रम् अविचार्य प्रियं कुर्यात् तत् मित्रं मित्रम् उच्यते। अधुना शब्दार्थान् पश्यामः। करौ इत्यत्र कर इति अकारान्त पुंलिङ्ग शब्दः प्रथमा विभक्तेः द्विवचनान्तम् अस्ति, अर्थात् हस्तौ इति। शरीरस्य इत्यत्र शरीर इति अकारान्त नपुंसकलिङ्ग शब्दः षष्ठी विभक्तेः एकवचनम् अस्ति। इव इति सादृश्यवाचक अव्ययपदम् अस्ति। पक्ष्मणि इत्यत्र पक्ष्मन् इति नकारान्त नपुंसकलिङ्ग शब्दः प्रथमा विभक्तेः द्विवचनम् अस्ति, अर्थात् नेत्रों की पलकें इति हिन्द्यर्थः। आङ्ग्लभाषायाम् आईलिड इति। नेत्रयोः इत्यत्र नेत्र इति अकारान्त नपुंसकलिङ्ग शब्दः षष्ठी विभक्तेः द्विवचनान्तं विद्यते, अर्थात् नयनयोः इति। यत् इति यद् दकारान्त सर्वनाम नपुंसकलिङ्ग शब्दस्य प्रथमा विभक्तेः एकवचनान्तम् अस्ति, अर्थात् यः प्राणी इति भावः। मित्रम् इत्यत्र मित्र अकारान्त नपुंसकलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् सखा। अविचार्य इत्यत्र अव्ययपदम् अस्ति, अर्थात् न विचार्य अथवा न चिन्तयित्वा इति भावः। प्रियम् अर्थात् शोभनम् अथवा समीचीनम् इति। कुर्यात् इत्यत्र कृ धातुः विधिलिङ् लकारस्य प्रथमपुरुषस्य एकवचनान्तम् अस्ति, अर्थात् करोतु इति भावः। तत् इति तद् दकारान्त सर्वनाम नपुंसकलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनान्तम् अस्ति, अर्थात् सः इति भावः। उच्यते इति वच् धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् कथ्यते। इदानीं श्लोकस्य भावार्थं पश्यामः। यथा हस्तौ स्वभावेन शरीरस्य रक्षां कुरुतः पक्ष्मणि स्वभावेन नेत्रयोः रक्षां कुरुतः तथैव सन्मित्रं स्वभावेन एव मित्रस्य हितं चिन्तयति तदेव मित्रं कथ्यते। यतो हि एते स्वाभाविकरूपेण एव
हितं चिन्तयन्ति। सम्प्रति प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। रक्षां करोति। कौ शरीरस्य रक्षां कुरुतः? हस्तौ अर्थात् करौ शरीरस्य रक्षां कुरुतः। हस्तौ कथं शरीरस्य रक्षां कुरुतः? हस्तौ स्वभावेन अर्थात् अविचार्य शरीरस्य रक्षां कुरुतः। के नेत्रयोः रक्षां कुरुतः? पक्ष्मणि नेत्रयोः रक्षां कुरुतः। पक्ष्मणि इत्यनेन कः भावः अस्ति? पक्ष्मणि इत्यनेन आँखों की पलकें आईलिड इति भावः अस्ति। पक्ष्मणि नेत्रयोः कथं रक्षां कुरुतः? पक्ष्मणि नेत्रयोः स्वभावेन रक्षां कुरुतः। स्वभावेन मित्रस्य हितं चिन्तयति तत् किं कथ्यते? स्वभावेन मित्रस्य हितं चिन्तयति तत् मित्रं कथ्यते। प्रियम् इत्यनेन कः आशयः अस्ति? प्रियम् इत्यनेन समीचीनम् इति आशयः अस्ति। इदानीं सप्तमश्लोकस्य भावम् अवगच्छामः। आरभन्तेऽल्पमेवाज्ञाः कामं व्यग्राः भवन्ति च महारम्भाः कृतधियस्तिष्ठन्ति च निराकुलाः। मनुस्मृतिः इति ग्रन्थात् गृहीतः अयं श्लोकः। श्लोकस्य पदच्छेदः अस्ति आरभन्ते अल्पम् एव अज्ञाः कामं व्यग्राः भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः। अन्वयः अज्ञाः अल्पम् एव आरभन्ते कामं व्यग्राः च भवन्ति कृतधियः महारम्भाः निराकुलाः च तिष्ठन्ति। इदानीं शब्दार्थान् बोधयामः। अज्ञाः इत्यत्र अज्ञ इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् ज्ञानरहिताः अथवा मूर्खाः इति। अल्पम् इति अव्ययपदम् अस्ति, अर्थात् न्यूनम्। आरभन्ते इत्यत्र आ उपसर्गः रभ धातुः लट् लकारस्य प्रथमपुरुषस्य बहुवचनं विद्यते, अर्थात् प्रारम्भं कुर्वन्ति। कामम् इत्यत्र काम इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् अभीष्टम् अथवा इच्छितम् इति भावः। व्यग्राः इत्यत्र वि उपसर्गः अग् धातुः रक् प्रत्ययः व्यग्र इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् व्याकुलाः इति। भवन्ति अर्थात् सन्ति। कृतधियः इत्यत्र कृतधी इति ईकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् बुद्धिमन्तः महापुरुषाः इति भावः। महारम्भाः इत्यत्र महारम्भ इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः बहुवचनान्तं वर्तते, अर्थात् दृढसङ्कल्पपूर्वकम् आरम्भाः इति। निराकुलाः इत्यत्र निराकुल इति अकारान्त पुंलिङ्गशब्दः प्रथमा विभक्तेः बहुवचनान्तं विद्यते, अर्थात् अनुद्विग्नाः अथवा अखिन्नाः इति। तिष्ठन्ति इत्यत्र स्था इति उभयपदी धातुः लट् लकारस्य प्रथमपुरुषस्य बहुवचनम् अस्ति, अर्थात् उपविशन्ति इति। इदानीं भावार्थं पश्यामः। ज्ञानरहिताः जनाः अल्पं कार्यं स्वीकृत्य प्रारम्भं कुर्वन्ति, अथवा कार्ये विघ्नाः भविष्यन्ति इति चिन्तयित्वा कार्यस्य प्रारम्भम् एव न कुर्वन्ति, अपितु कार्यस्य च मध्ये एव धैर्यं त्यजन्ति। परन्तु उत्तमजनाः महत्कार्यं स्वीकृत्य प्रारम्भं कुर्वन्ति, कार्यं कुर्वन्तः अपि कदापि कार्यं धैर्यं च न त्यजन्ति।
उत्तमजनाः स्वकीयविकासार्थम् अहर्निशं कार्यं कुर्वन्ति। सम्प्रति प्रश्नोत्तरमाध्यमेन भावावबोधनं पश्यामः। आरभन्ते अर्थात् प्रारम्भं कुर्वन्ति। के आरभन्ते? ज्ञानरहिताः जनाः आरभन्ते। ज्ञानरहिताः जनाः किम् आरभन्ते? ज्ञानरहिताः जनाः कार्यम् आरभन्ते। ज्ञानरहिताः जनाः कियत् कार्यम् आरभन्ते? ज्ञानरहिताः जनाः न्यूनम् अर्थात् अल्पं कार्यम् आरभन्ते। किं ज्ञानरहिताः जनाः न्यूनं कार्यं स्वीकृत्य निरन्तरं कार्यं कुर्वन्ति? न, ज्ञानरहिताः जनाः न्यूनं कार्यं स्वीकृत्य निरन्तरं कार्यं न कुर्वन्ति। ते तु मध्ये व्यग्राः अपि भवन्ति। व्यग्राः इत्यनेन कः आशयः अस्ति? व्यग्राः इत्यनेन आशयः व्याकुलाः इति अस्ति। के व्याकुलाः न भवन्ति? बुद्धिमन्तः जनाः व्याकुलाः न भवन्ति। बुद्धिमन्तः जनाः कियत् कार्यं स्वीकृत्य व्याकुलाः न भवन्ति? बुद्धिमन्तः जनाः महत् कार्यं स्वीकृत्य अपि व्याकुलाः न भवन्ति। बुद्धिमन्तः जनाः कियत् कार्यम् आरभन्ते? बुद्धिमन्तः जनाः महत् कार्यम् आरभन्ते। निराकुलाः इत्यनेन कः अभिप्रायः अस्ति? निराकुलाः इत्यनेन अभिप्रायः अनुद्विग्नाः अथवा अखिन्नाः इति अस्ति। अधुना अष्टमश्लोकस्य भावम् अवगच्छामः। यः पठति लिखति पश्यति परिपृच्छति पण्डितानुपाश्रयति तस्य दिवाकरकिरणैः नलिनीदलमिव विकास्यते बुद्धिः। शिशुपालवधम् इति ग्रन्थात् गृहीतः अयं श्लोकः। इदानीं पदच्छेदं कुर्मः। यः पठति लिखति पश्यति परिपृच्छति पण्डितान् उपाश्रयति तस्य दिवाकरकिरणैः नलिनीदलम् इव विकास्यते बुद्धिः। अन्वयः अस्ति यः पठति लिखति पश्यति परिपृच्छति पण्डितान् उपाश्रयति दिवाकरकिरणैः नलिनीदलम् इव तस्य बुद्धिः विकास्यते। अधुना शब्दार्थान् बोधयामः। यः इत्यत्र यद् इति दकारान्त सर्वनाम पुंलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् जनः अथवा नरः इति भावः। पठति इत्यत्र पठ धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् अध्ययनं करोति इति। लिखति इति लिख् धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् लेखनं करोति। पश्यति इति दृश् धातोः लट् लकारस्य प्रथमपुरुषस्य एकवचनान्तं वर्तते, अवलोकयति इत्यर्थः। परिपृच्छति इत्यत्र परि उपसर्गः प्रच्छ धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् प्रश्नं करोति। पण्डितान् इत्यत्र पण्डित इति अकारान्त पुंलिङ्गशब्दः द्वितीया विभक्तेः बहुवचनान्तरूपं विद्यते, अर्थात् विदुषः। उपाश्रयति इत्यत्र उप आ उपसर्गः श्री धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् उपगच्छति, ज्ञानाय विदुषां सम्पर्कं करोति इति। दिवाकरकिरणैः इत्यत्र दिवा उपपद कृ धातुः अच् प्रत्ययः कृ धातुः ल्यु अन् प्रत्ययः दिवाकरकिरण इति अकारान्त पुंलिङ्गशब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् सूर्यकिरणैः इति। नलिनीदलम् इत्यत्र नलिनीदल इति अकारान्त नपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात्
पङ्कजदलम् इव इति सदृशार्थवाचक अव्ययपदम् अस्ति। तस्य इत्यत्र तद् इति दकारान्त सर्वनाम पुंलिङ्गशब्दः प्रथमा विभक्तेः एकवचनान्तम् अस्ति, अर्थात् जनस्य इति भावः। बुद्धिः इत्यत्र बुद्धि इति इकारान्त स्त्रीलिङ्ग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् धीः इत्यर्थः। विकास्यते इत्यत्र वि उपसर्गः कस् धातुः लट् लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, अर्थात् विकसितं भवति इति भावः। इदानीं भावार्थं पश्यामः। यः सदैव अध्ययनं करोति, लेखनं करोति, पश्यति, प्रश्नं करोति, चर्चां करोति वा ज्ञानाय विदुषां पार्श्वे गच्छति, तस्य बुद्धेः विकासः सूर्यकिरणैः पङ्कजदलम् इव भवति। अर्थात् बुद्धेः सम्यक् विकासार्थं पठनं, लेखनं, परिप्रश्नः इत्यादि क्रियाविधिभिः सदैव अभ्यासः कर्तव्यः। सम्प्रति प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। विकास्यते अर्थात् विकसितं भवति। यः इति सर्वनामपदं कस्य कृते प्रयुक्तं वर्तते? यः इति सर्वनामपदं मनुष्यस्य कृते प्रयुक्तं वर्तते। कस्य बुद्धिः विकसिता भवति? यः पठति, लिखति, पश्यति, परिपृच्छति, पण्डितान् उपाश्रयति, तस्य बुद्धिः विकसिता भवति। पठति इत्यनेन कः भावः अस्ति? पठति अर्थात् अध्ययनं करोति इति भावः अस्ति। लिखति इत्यनेन कः भावः अस्ति? लिखति अर्थात् लेखनं करोति इति भावः अस्ति। पश्यति इत्यनेन कः आशयः अस्ति? पश्यति इत्यनेन अवलोकयति इति आशयः अस्ति। परिपृच्छति इत्यनेन कः अभिप्रायः वर्तते? परिपृच्छति इत्यनेन प्रश्नं करोति इति अभिप्रायः वर्तते। उपाश्रयति इत्यनेन कः भावः? उपाश्रयति इत्यनेन समीपं गच्छति इति भावः अस्ति। तस्य इति सर्वनामपदं कस्य कृते प्रयुक्तं? तस्य इति सर्वनामपदं मनुष्यस्य कृते प्रयुक्तं। तस्य बुद्धिः कीदृशी विकसति? तस्य बुद्धिः सूर्यकिरणैः नलिनीदलम् इव विकसति। नलिनीदलम् इत्यनेन कः अभिप्रायः अस्ति? नलिनीदलम् इत्यनेन पङ्कजदलम् इति अभिप्रायः अस्ति। अस्मिन् श्लोके इव इति अव्ययपदेन कः भावः अस्ति? अस्मिन् श्लोके इव इति अव्ययपदेन सदृशार्थवाचकः इति भावः अस्ति। अन्तिमश्लोकस्य भावम् अवगच्छामः। अद्रोहः सर्वभूतेषु कर्मणा मनसा गिरा अनुग्रहश्च दानञ्च शीलमेतत् प्रशस्यते। सुभाषितरत्नभाण्डागारम् इति ग्रन्थात् गृहीतः अयं श्लोकः। अधुना पदच्छेदं कुर्मः। अद्रोहः सर्वभूतेषु कर्मणा मनसा गिरा अनुग्रहः च दानं च शीलम् एतत् प्रशस्यते। सम्प्रति अन्वयं बोधयामः। कर्मणा मनसा गिरा च सर्वभूतेषु अद्रोहः कर्तव्यः। अनुग्रहः दानं च एतत् शीलं प्रशस्यते। अधुना शब्दार्थान् पश्यन्तु। कर्मणा इत्यत्र कर्मन् नकारान्त नपुंसकलिङ्गशब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् कार्येण इति। मनसा इत्यत्र मनस् सकारान्त नपुंसकलिङ्गशब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् चित्तेन अथवा हृदयेन। गिरा इत्यत्र गिर् इति रकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तेः एकवचनम् अस्ति, अर्थात् वाचा इति। सर्वभूतेषु इत्यत्र सर्व उपपद भूधातुः क्तः प्रत्ययः सर्वभूत अकारान्त शब्दः सप्तमी विभक्तेः बहुवचनम् अस्ति,
अर्थात समस्त जीवेषु सर्वप्राणिषु इति। अद्रोहः इत्यत्र न अव्यय उपपद द्रोह धातुः घञ् प्रत्ययः अद्रोह इति अकारान्त पुंलिंग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात अदोषः अथवा अहिंसा इति। अनुग्रहः इत्यत्र अनु उपसर्गः ग्रह धातुः अप् प्रत्ययः अनुग्रह इति अकारान्त पुंलिंग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात उपकारः इति। दानम् इत्यत्र दान इति अकारान्त नपुंसकलिंग शब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात उपहारः इति। एतत् इति सर्वनाम नपुंसकलिंग शब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात इदम् इत्यर्थः। शीलम् इत्यत्र शील इति नपुंसकलिंग प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात स्वभावः अथवा चरित्रम् इति। प्रशस्यते इत्यत्र प्र उपसर्गः शंस् धातुः लट् लकार कर्मवाच्ये एकवचनरूपम् अस्ति, अर्थात प्रशंसा क्रियते इति। भावार्थः विद्यते अस्माकं भावना एतादृशी भवेत् यत् सर्वेषां प्राणिनां कल्याणं मनसा वाचा कर्मणा च सर्वदा भवेत्। अस्माभिः अथवा सर्वैः कदापि हिंसा न करणीया, सर्वैः अनुग्रहः कर्तव्यः, दानं च करणीयम्। एतैः कार्यैः सर्वेषां चरित्रस्य निर्माणं भवति। सम्प्रति प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। अद्रोहः अर्थात् अहिंसा। का न कर्तव्या? हिंसा न कर्तव्या। कैः हिंसा न कर्तव्या? अस्माभिः अथवा सर्वैः हिंसा न कर्तव्या। सर्वैः हिंसा कुत्र न कर्तव्या? सर्वैः हिंसा समस्त प्राणिषु न कर्तव्या। सर्वैः हिंसा समस्त प्राणिषु कथं न कर्तव्या? सर्वैः हिंसा समस्त प्राणिषु कर्मणा न कर्तव्या। सर्वैः हिंसा समस्त प्राणिषु पुनः केन न कर्तव्या? सर्वैः हिंसा समस्त प्राणिषु पुनः चित्तेन न कर्तव्या। सर्वैः हिंसा समस्त प्राणिषु पुनः कया न कर्तव्या? सर्वैः हिंसा समस्त प्राणिषु पुनः वाचा न कर्तव्या। किं सर्वैः हिंसा समस्त प्राणिषु कर्मणा मनसा वाचा च न कर्तव्या? आम्, सर्वैः हिंसा समस्त प्राणिषु कर्मणा मनसा वाचा च न कर्तव्या। शीलम् इत्यनेन कः भावः अस्ति? शीलम् इत्यनेन उत्तमस्वभावः इति भावः अस्ति। प्रशस्यते अर्थात् कथ्यते। शीलं किं कथ्यते? अहिंसायाः अभावः, अनुग्रहः, दानं च शीलं कथ्यते। अनुग्रह इत्यनेन कः अभिप्रायः अस्ति? अनुग्रह इत्यनेन उपकारः इति अभिप्रायः अस्ति। दानम् इत्यनेन कः भावः अस्ति? दानम् इत्यनेन उपहारः अथवा कस्यापि वस्तुनः समर्पणम् इति भावः अस्ति। एतावता अस्माभिः ऋतिका इति पाठ्यपुस्तकस्य प्रथमभागस्थ तृतीयः पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।